अथ पुरुषो ह वै नारायणो कामयत प्रजा सृजेयेति। नारायणात् प्राणो जायते। मनः सर्वेन्द्रियाणि च। खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी। नारायणाद् ब्रह्मा जायते। नारायणाद्रुद्रो जायते। नारायणादिन्द्रो जायते। नारायणात् प्रजापतयः प्रजायन्ते। नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि। नारायणाद्देव समुत्पद्यन्ते। नारायणे प्रवर्तन्ते।